श्री गोपाल सहस्रनाम स्तोत्रम् अथ श्री गोपाल कवचम्। श्री महादेव उवाच अथ वक्ष्यामि कवचम् गोपालस्य जगद्गुरोः यस्य स्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। शृणु देवि प्रवक्ष्यामि सावधानावधारय। नारदोऽस्य ऋषिर्देवी छन्दोनुष्टुबुधाहृतम्। देवता बालकृष्णस्य चतुर्वर्गप्रदायकः। शिरो मे बालकृष्णस्य पातु नित्यं मम श्रुतिः। नारायणः पातु कण्ठं गोपीवन्द्यः कपोलकम्। नासिके मधुहा पातु चक्षुषी नन्दनन्दनः। जनार्दनः पातु दन्तानधरं माधवस्तथा। ऊर्ध्वोष्ठं पातु वाराहः शिवुकं केशिसूदनः। हृदयं गोपिकानाथो नाभिं सेतुप्रदः सदा। हस्तौ गोवर्धनधरः पादौ पीताम्बरोऽवतु। कराङ्गुलिः श्रीधरो मे पादाङ्गुलिः कृपामयः। लिङ्गं पातु गदापाणिर्बालक्रीडामनोरमः। जगन्नाथः पातु पूर्वं श्रीरामोऽवतु पश्चिमम्। उत्तरं कैटभारिश्च दक्षिणं हनुमत्प्रभुः। आग्नेयां पातु गोविन्दो नैऋत्यां पातु केशवः। वायव्यां पातु दैत्यारीरैशान्यां गोपनन्दनः। ऊर्ध्वं पातु प्रलम्बारीरथः कैटभमर्दनः। शयानं पातु भूतात्मा गतिं पातु श्रियः पतिः। शेषः पातु निरालम्बे जाग्रद्भावे ह्यपाम्पतिः। भोजने केशिहा पातु कृष्णः सर्वाङ्गसन्धिषु। गणनासु निशानाथो दीवानाथो दिदक्षये। इति ते कथितं दिव्यं कवचं परमाद्भुतम्। यः पठेन्नित्यमेवेदं कवचं प्रयतो नरः तस्याशु विपदो देवी नश्यन्ति रिपुसंहताः। अन्ते गोपालचरणं प्राप्नोति परमेश्वरी। त्रिसन्ध्यमेकसन्ध्यं वा यः पठेत् शृणुयादपि तं सर्वदा रमानाथः परिपातु चतुर्भुजः। तज्ज्ञात्वा कवचं देवी गोपालं जपयेद्यदि सर्वं तस्य वृथा देवी जपहोमार्चनादिकम्। सशस्त्रघातं सम्प्राप्य मृत्युमेति न संशयः। पार्वती उवाच कैलासशिखरे रम्ये गौरी पृच्छति शङ्करम्। ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः। त्वमेव पूज्यसे लोकैर्ब्रह्म विष्णु सुरादिभिः। नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर। आश्चर्यम् इदमत्यन्तं जायते मम शङ्कर। तत्प्राणेश महाप्राज्ञ संशयं छिन्धि शङ्कर। श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे। रहस्यातिरहस्यं च यत्पृच्छसि वरानने। श्रीसुहावन्महादेवी पुनस्त्वं परिपृच्छसि। गोपनीयं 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 प्रयत्नतः। दत्ते च सिद्धिहानिः स्यात् तस्माद् यत्नेन गोपयेत्। इदं रहस्यं परमं पुरुषार्थप्रदायकम्। धनरत्नौघमाणिक्य तुरङ्गमगजादिकम्। ददाति स्मरणादेव महामोक्षप्रदायकम्। तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये। योऽसौ निरञ्जनो देवश्चित्स्वरूपी जनार्दनः। संसारसागरोत्तारकारणाय सदा नृणाम्। श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति। ततो लोका महामूढा विष्णुभक्तिविवर्जिताः। निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः। निरञ्जनो निराकारो भक्तानां प्रीतिकामदः। वृन्दावनविहाराय गोपालं रूपमुद्वहन्। मुरलीवादनाधारी राधायै प्रीतिमावहन्। अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः। श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोदितः। धरिणी माता यशोदानन्ददायिनी। द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः। ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी। जातो वन्यां मुकुन्दोऽपि मुरलीवेदरेचिता। तया सार्धं वचः कृत्वा ततो जातो महीतले। संसारसार सर्वस्वं श्यामलं महदोज्ज्वलम्। एतज्ज्योतिरहं वेद्यं चिन्तयामि
विनायस्तु श्यामतेजः समर्चयेत् जतेर्वा ध्यायते वापि स भवेत् पादकी शिवे स ब्रह्मः सुरापि च स्वर्णस्तेयी च पञ्चमः एतैर्दोषैर्विलिप्येत तेजोभेदान् महेश्वरी तस्मात् ज्योतिरभूद्वेधा राधा माधवरूपकम् तस्मादिदं महादेवी गोपालेनैव भाषितम् दुर्वाससो मुनेर्मोहे कार्तिक्यं रासमन्दरे ततः पुष्टवती राधा सन्देहं भेदमात्मनः निरञ्जनात् समुत्पन्नं मायाधीतं जगन्मयी श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वे विरला वैष्णवास्तथा कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्मात् यत्नेन गोपयेत् अस्य श्री गोपालसहस्रनामस्तोत्रमन्त्रस्य श्रीनारदऋषिः अनुष्टुप्छन्दः श्रीगोपालदेवता कामो बीजम् मायाशक्तिः चन्द्रः कीलकम् श्रीकृष्णचन्द्रभक्तिरूप फलप्राप्तये श्रीगोपालसहस्रनामस्तोत्रजपे विनियोगः इति मूलमन्त्रः। ॐ क्लां अङ्गुष्ठाभ्यां नमः। ॐ क्लीं तर्जनीभ्यां नमः। ॐ क्लूं मध्यमाभ्यां नमः। ॐ क्लैं अनामिकाभ्यां नमः। ॐ क्लौं कनिष्ठाभ्यां नमः। ॐ क्लः करतलकरपृष्ठाभ्यां नमः। ॐ क्लां हृदयाय नमः। ॐ क्लीं शिरसे स्वाहा। ॐ क्लूं शिखायै वषट्। ॐ क्लैं कवचाय ॐ क्लौं नेत्राभ्यां वौषट्। ॐ क्लः अस्त्राय फट्। अथ ध्यानम् कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेशितो विजयते गोपालचूडामणि फुल्लेन्दीवरकान्तिमीन्दुवदनं वरहावतं सप्रियम् श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरम् गोपीनां नयनोत्पलाचिततरुं गोगोपसङ्खावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। ॐ ह्रीं देवः कामदेवः कामबीज शिरोमणि श्रीगोपालो महीपालः सर्ववेदान्तपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसु मत्स्यो भीमः कुर्भर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महीचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकः सुभावः दुर्वासा कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोस्वामी गोकुलेन्द्रस्य गोवर्धनवरप्रदः नन्दादी गोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलः स्वरभूषणः रामो नीलाम्बरो देवो हरि दुर्मदमर्दनः सहस्राक्षः पुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलाराधिः प्रपूजितः कुमारी वरदाता च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवतीरमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयिता राधी राधा चित्तप्रमोदकः राधा रतिसुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्भोज षट्परः राधा लिङ्गन सम्मोहो राधा नर्तन कौतुकः राधा संजात सम्प्रीतो राधा काम फलप्रदः वृन्दापतिः
प्रजापतिः कोशनिधिः कोकशोकविनाशनः चन्द्रपतिश्चन्द्रपतिः षण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामोजितक्रोध मोहो मोहान्धभञ्जनः वृषभानुभवो भावी काश्यपिः करुणानिधिः कोलाहलो हरिहारी हेळि हरधरप्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विधुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहणेयो जरासन्धवधो मलः नागो नवाम्भो विरुतो विरहावरदो बली गोपथो विजयी विद्वान् शिपीरिष्टः सनातनः परशुरामवचो ग्राही वरग्राही श्रीकालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्राता जराव्याधि विघातकः द्वारकावास तत्त्वज्ञो हुताशनवरप्रदः यमुना वेगसंहारी नीलाम्बरधरः प्रभुः विभूषणासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्ष्यो वंशविनाशनः वामनो वामनीभूतो वामनो वामनारूढः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दामबद्धा होयि शमी भक्तानुकारी भगवान् केशवो जलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटि सुशीतलः रविकोटि प्रतीकाशो वायुकोटि महाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमली कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियोदान्तो रामो राजीवलोचनः लङ्काधीपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कुलः केशिकंसवधोमरः माधवो मधुहा माध्वी माध्विको माधवी मधुः मुञ्जाटवी गाहमानो धेनुकारीर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डिरवनसंखः तृणावर्तकदाकारी वृषभानुसुतापतिः राधाप्राणसमो राधा वदनाब्जमधुव्रतः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गीरङ्गमहीरुह कामः कामारिभक्तोऽयं पुराणः पुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तावरो मुनिः वृषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मरुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरा वल्लभो धुरी भ्रमरः कुन्तली कुन्ती सूतरक्षी महामखी यमुना वरदाता च कश्यपस्य वरप्रदः शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजोजयः फाल्गुनः फाल्गुनसखो विराधवधकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अङ्कुशो भूसुरो भामो भ्रामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मजः प्रद्युम्नो वरकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीरामशोभाढ्यो जलन्धर विनाशनः शूरः सूर्यो मृताण्डश्च भास्करो विश्वपूजितः रविस्तमोहाबन्धिश्च बाणवो बडवानरः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दनाथो विरोधकः प्रपञ्ची पञ्चरूपश्च लता गुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा
ताप्ती गण्डकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयो मृतामयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णु सचीपतिः वंशो वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बलो बालाबलाहकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रय पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायी महामखी वृषो वृषाकपिः कालः कालिदमनकारकः कुब्जभाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः कामः श्यामः सुखः श्रीलः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तम इषु प्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्धाता त्राता क्रूरपरायणः प्रलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनीवनाध्यक्षो महावन्द्यो महामुनिः स्यमन्तकमणि प्राज्ञो विद्यो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वर्धिष्णु सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता शाम्बकुष्ठविनाशनः रुक्मिणी हरणः प्रेमा प्रेमी चन्द्रावलीपति श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः सोऽश्रेयसं शिवं भद्रं भावुकं भविकं शुभम् शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णकामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादरकः मिली हीली गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी शाखी वटः पिप्पलकः कृती म्लेच्छः कालहन्ता च यशोदाय स एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तो परायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रां शूर्महाभानुर्वीरबाहुर्महोदधिः समुद्रो भीरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदायामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कमलाश्वतरो रामो रामायण प्रवर्तकः द्वैदिवो दिवसो दिव्यो भव्यो भावी भयावहः पार्वती भाग्यसहितो भर्ता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारी लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमारीर्यमलो यामी यामविधायकः वंसुली पांसुली पांसु पाण्डुरर्जुनवल्लभः ललिता चन्द्रिका माली मालिमालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्ष्य चिन्तामणिः प्रभुः मणिदीनमणिश्चैव केदारो वदरीश्रयः वदरीवनसम्प्रीतो व्यासः सत्यवती सुतः अमरारेर्निहन्ता च सुधा सिन्धुर्विधूदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीरः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणि कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणो नित्यो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्माणनायको नित्यो नीलजीमुदसन्निधः कलाक्षयश्च सर्वज्ञः कमलारूपधरः
तत्परः ऋषिकेशः पीतवासा वासुदेव प्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनो विभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणि सुविक्रमः अनिरुद्धः चक्ररथः शार्ङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः कृणावर्तान्तको भीमः साहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनारिर्नृकेशरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो प्रतर्क्यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचरित्रकीर्तनः कोटिमन्मथ सौन्दर्य जगन्मोहन विग्रहः मन्दस्मिततमो गोपो गोपिका परिवेशितः फुल्लारविन्दनयनश्चाणुरान्धरिसोदनः इन्दीवरदल श्यामो बर्हिवरहावतंसकः मुरलीनीनदाह्लादो दिव्यमाल्याम्बरावृतः कपोलयुगः शुभ्रयुगालः शूललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षा चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टचक्रनिवर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जिररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी नाथमन्मथ वैभवः गोपलाली प्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारकोन्मूलकारणः सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरसंहारी मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्यभिकरो यदुशेखरः जरासन्धकुलध्वंसी कंसरातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्मुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्नजीति लक्ष्मणासमुपासितः सुधाकरकुले जातोऽनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकापट्टनस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वेद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्ध सात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणम् गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसन्धः सत्यधर्मपरायणः आपन्नातिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्माटकवैभवः भक्तिवशो गुणातीतः सर्वैश्वर्यप्रदायकः नवघोषसुतद्वेषी वाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नरसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिवन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथो जयी अव्याहतबलैश्वर्यसम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षत्रज्ञो ज्ञानदायकः योगिहृत्पङ्कजावासो योगमायासमन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राणसाक्षिचेतः प्रसारकः सूक्ष्मः सर्वगतो देही ज्ञानदर्पणगोचरः दत्तोत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः
श्रीनिवासः सदानन्दी विश्वमूर्तिर्महाप्रभु सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्री नित्यमङ्गलः विभाजितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलशान्तविग्रहः गोपाङ्गनावृतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चोरजारशिखामणिः परं ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्रशेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनाः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्वभक्ताघोघनिकन्तनः अपारकरुणा सिन्धुर्भगवान् भक्तवत्सलः अथ फलश्रुतिः इति श्रीराधिकानाथ सहस्रनामकीर्तितम् स्मरणात् पापराशीनां खण्डनं मृत्युनाशनम् वैष्णवानां प्रियकरं महारोगनिवारणम् ब्रह्महत्यासुरापानं परस्त्रीगमनं तथा परद्रव्यापहरणं परद्वेषसमन्वितम् मानसं वाचिकं कायं यत्पापं पापसम्भवम् सहस्रनामपठनात् सर्वं नश्यति तत्क्षणात् महादारिद्र्ययुक्तोऽपि वैष्णवो विष्णुभक्तिमान् कार्तिकां सम्पठेदातो शतमष्टोत्तरं क्रमात् पीताम्बरधरो धीमान् सुगन्धपुष्पचन्दनैः पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च राधाध्यानाङ्कितो धीरो वनमाला विभूषितः शतमष्टोत्तरं देवी पठेन्नाम सहस्रकम् चैत्रे शुक्ले च कृष्णे च कुः सङ्क्रान्तिवासरे पठितव्यं प्रयत्नेन त्रैलोक्यं मोहयेत् क्षणात् तुलसीमालया युक्तो वैष्णवो भक्तितत्परः रविवारे च शुक्ले च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः पठेन्नाम सहस्रं च ततः सिद्धिः प्रजायते महानिशायां सततं वैष्णवो यः पठेत् सदा देशान्तरगता लक्ष्मी समायाति न संशयः त्रैलोक्ये च महादेवी सौन्दर्यः काममोहिता मुग्धा स्वयं समायान्ति वैष्णवं च भजन्ति ताः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गुर्विणी जनयेत् पुत्रं कन्या विन्दति सत्पतिम् राजानो वश्यतां यान्ति किं पुनः क्षुद्रमानवाः सहस्रनामः श्रवणात् पठनात् पूजनात् प्रिये धारणात् सर्वमाप्नोति वैष्णवो नात्र संशयः वंशीवटे चान्यवटे तथापि परकेथवा कदम्बपादपतले गोपालमूर्तिसन्निधौ यः पठेद् वैष्णवो नित्यं स याति हरिमन्दिरम् कृष्णेनोक्तं राधिकायै मयि प्रोक्तं पुरा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितम् मया त्वयि वरारोहे प्रोक्तमेतत् सुदुर्लभम् गोपनीयं प्रयत्नेन न प्रकाश्यं कथञ्चनम् शठाय पापिने चैव लम्पटाय विशेषतः न दातव्यं कदाचन देयं शिष्याय शान्ताय विष्णुभक्तिरताय च गोदान ब्रह्मयज्ञाने वाजपेय शतस्य च अश्वमेधसहस्रस्य फलं पाठे भवेत् ध्रुवम् मोहनं सम्भलं चैव मारणोच्चाटनादिकम् यद्यद्वाञ्छति चित्तेन तत्तत् प्राप्नोति वैष्णवः एकादश्यां नरः स्नात्वा सुगन्धिद्रव्यतैलकैः आहारं ब्राह्मणं दत्त्वा दक्षिणां स्वर्णभूषणम् ततः आरम्भकर्तास्य सर्वं प्राप्नोति मानवः शतावृत्तसहस्रं च यः पठेद् वैष्णवो जनः श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात् यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति न माली न च दुर्भिक्षं नोपसर्गभयं क्वचित् सर्पादिभूतयक्षाद्या नश्यन्ति नात्र संशय श्रीगोपालो महादेवी वसे तस्य गृहे सदा गृहे यत्र सहस्रं च नाम्नां तिष्ठति पूजितम् इति श्री सम्मोहनतन्त्रे श्रीहरपार्वती संवादे त्रैलोक्यमोहनं श्रीगोपालसहस्रनामस्तोत्रं सम्पूर्णम्।